चतुष्षष्ट्या तन्त्रैः सकलमपि संधाय भुवनम् स्थितस्तत्तत्सिद्धि प्रसव परतन्त्रैः पशुपतिः पुनस्त्वं निर्बन्धात् अखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदितम् शिवशक्तिः कामः क्षितिरतरविशीतकिरणः स्मरोहंसशक्रः तदनु च परामारहरयः अमीर्लेखाभिः सुसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिकृतधाराकुतिशतैः शरीरं त्वं शम्भोः शशिभिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अत शेषशेषित्ययमुभयसाधारणतया स्थितः सम्बन्धो वा समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारतिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृषे तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यभक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीं अपि शिवसमानव्यवसिताम् ययो कान्त्या यान्त्याः शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्त विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वम् किमपि महतां मानसचरम् यदालापादष्टादशगुणित विद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमद्भ्यः पय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम् तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वं तं शक्त्या
तिमिर परिपन्ति स्फुरणया स्फुरन्नानारत्नाभरण परिणद्येन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्।